जय श्रीमन्नारायण। पुरुषोत्तम मासको पावन अवसरमा हजुरहरूले श्रीमद् भगवत गीताको पाठलाई श्रवण गर्दै हुनुहुन्थ्यो, जस अन्तर्गत 11 अध्यायसम्मको पाठलाई हजुरहरूले श्रवण गरिसक्नु भएको छ। अबको पाठमा 12 अध्यायदेखिको पाठ हजुरहरूले श्रवण गर्नुहुनेछ। जय श्रीमन्नारायण, जय श्री राधे। ओम श्री परमात्मने नमः। लक्ष्मीनाथ समारंभां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परां। श्रीयोगिराज रघुनाथ गुरोर्प्रशिष्यं श्रीमद् तमसीशरत्नं वेदान्तयुग्मनिपुणं सुलभं सुशीलं श्रीदेवराजगुरुवर्यमहं प्रपद्ये। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सतयुक्ता ये भक्तास्त्वं पर्युपासते ये चाक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपितास्ते मे युक्ततमा मतः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र मगमच्चिन्त्यं च कुटस्थमचलं ध्रुवम्। संयम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तं सक्तचेतसाम् अव्यक्त्या हि गतिर्दुःखं देहमद्भिरवाप्यते। हेतुः सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि नाचिरात् पार्थं मय्यावेशितचेतसां। मय्यैव मन आधस्त्वः मयिं बुद्धिं निवेशय निवसिष्यसि मय्यैव अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान्। श्रेयो हि ज्ञानमाभ्यासं दयज्ञानं विशिष्यते ध्यानात् कर्मफलत्याग ततः शान्ति अनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहंकार समदुःखसुखक्षमी सन्तुष्टः स तं योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिर्यो मे भक्तः समे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः। हर्षामर्षभयोद्वेगै मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः समे प्रियः समशत्रौ च मित्रे च तथा मानापमानयो शीतोष्णे सुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुति मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परम भक्तास्तेति मे प्रियः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानं यतज्ञानं मतं मम तत्क्षेत्रं यच्च यादिक्च यद्विकारी यतश्च यद् स च यो मे यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतन्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरः इच्छा द्वेषः सुखं दुःखं सङ्गातस्येतनाधृतिः एतच्छेत्रं समासेन सविकारमुदाहृतम् अमानित्वं दम्भित्वम् अहिंसां शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मा विनिग्रह इंद्रियार्थेषु वैराग्य मन अहंकार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्
असक्तिरणभिस्वङ्ग पुत्रदार गृहादिषु नित्यं च समच्चित्तत्वं मिष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वं मरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतद्ज्ञानमिति प्रोक्तं मज्ञानं यदन्यथा ज्ञेयं यत् प्रवक्ष्यामि यद्ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सतन्नास उच्यते सर्वतः पाणिपादं तद् सर्वतोक्षे शिरोमुखं सर्वतः स्तुतिमल्लोके सर्वमादृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सरभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मात्वात् तद्विज्ञेयं दूरतं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतः भर्ति च तज्ञेयं ग्रसिष्णु प्रविष्णु च ज्योतिषापि ज्योति तज्ज्योतिः तमसः परमच्युते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतविज्ञाय मद्भापायोपपद्यते प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकारांश गुणांशैव विद्धि प्रकृतिं भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोष्यः सदसन् सद्यो निजन्मसो उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मनमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्विममजानन्तः श्रुतवान्नेभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभः समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्वविनश्यन्तं य पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः य पश्यति तथात्मानम् अकर्तारं स पश्यति यथा भूतपृथग्भावमेकवस्तुनुपश्यति ततः एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वां परमात्मामव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सूक्ष्मदाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशत्यत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्र तथा कृत्स्नं प्रकाशयति भारतः क्षेत्रक्षेत्रज्ञयोरेव अन्तरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यद्ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गतः इदं ज्ञानमुपाश्रित्य मम सार्धम्यमागतः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्त्वं रजस्तम इति गूढः प्रकृतिसम्भवः निमृधन्ति महाबाहो देहि देहि नमव्ययम् तत्र सत्त्वं निर्मलत्वं प्रकाशकमनामयं सुखसङ्घेन बध्नाति ज्ञानः सङ्घेन चानघ रजोरागात्मकं विद्धि तृष्णः संगसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादलस्य निन्द्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः कर्मणि भारतः ज्ञानमावृत्य तु तमः
प्रमादे सञ्जयत्युतः रजस्तमश्चाभिभूय सत्त्वं भवति भारतः रजसत्त्वं तमश्चैव तमस्सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् इद्वृद्धं सत्त्वमित्युतः लोभः प्रवृत्तिरारम्भः कर्मणां समस्पृहा रजस्येतानि जायन्ते बिभृधे भरतर्षभः अप्रकाशो प्रवृत्तश्च प्रमादो मोद एव च तमस्येतानि जायन्ते बिभृधे कुरुनन्दनः यथा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृद् तदोत्तमविदां लोकान् मलानान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्म संगी सुजायते तथा प्रलीनः तमसि मूढयोनि सुजायते कर्मणः सुकृतस्याहो स्वात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसौ भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं पीति मदभावं सोऽधिगच्छति गुणनीतान् नित्यातन् त्रिन्देहि देहसमुद्भवं जन्ममृत्युजरादुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैलिङ्गैस्त्रिगुणानेतान् न तीनो भवति प्रभो किमहचार कथं चेतां स्त्रीगुणान्नति वर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेवं च पाण्डव न द्वेष्टि सम्पवृतानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो वा तिष्ठति नेङ्गते समः दुःख सुख स्वस्थ समलोष्टास्मकाञ्चनः तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्मसंस्तुतिः मानापमानयो तुल्यो मित्रारिपक्षयो सर्वारम्भ परित्यागी गुणातीत स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीतैन्यान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य वयस्य च स्वस्य च धर्मस्य सुखस्यैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वः मूलमधः शाखा मस्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविद् अधस्वर्धं प्रसिता तस्य शाखा गुणप्रवृद्धा विषयप्रबालः अधश्च मूलाननुसन्तानानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तु न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूल मसङ्गशस्त्रेण दृढेन छत्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसिता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्याभिनिवृत्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्तमूढा पदमव्ययं तद् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांसो जीवलोके जीवभूत सनातनः मनसष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदमाप्नोति यच्चाप्युत्क्रात्मतीश्वरः गृहीत्वैतानि संयातिर्वायुर्गन्ध निवासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनस्सायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्तात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यं महोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणः पानसमायुक्तं पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्देव विदेव चाहं द्वाइमो पुरुषो लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमः पुरुषस्तन्यः
परमात्मे उदाहृतः यो लोकत्रयमाविश्यः बिभर्तव्य ईश्वरः यस्मात् अक्षरमतीतोऽहम् अक्षरादपि चोत्तमः ततोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वः भावेन भारत इति गुह्यतमं शास्त्रं मीदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् कृतकृतश्च भारत। ओम तत्सइति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दया भूतेषु लोलुप्तं मार्दवं ह्रीरचापलं तेज क्षमा धृतिः शौचं अद्रोहो नातिमानिता भवन्ति सम्पदं देवी मभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थं सम्पदमासुरीं दैवी सम्पदविमोक्षाय निबान्धायासुरी मता मासुचः सम्पदं देवी अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च जनानां विदुरासुरः न शौचं नापि चाचारो न सत्यं ते सुविद्यते असत्यम् अप्रतिष्ठं ते जगन्नाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यात्माकहैतुकम् किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभन्त्युग्रकर्माणः क्षयाय जगतो हितः काममाश्रित्य दुष्पूरं दम्भः मानमदान्वितः मोहाद्गृहीत्वा सद्ग्राह प्रवर्तन्ते शुचिव्रतः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रितः कामुपभोगः परमा एतावदिति निश्चितः आसः पाशसतैर्बद्ध्वा कामः क्रोधपरायणः इहन्ते कामभोगार्थं मन्ये निर्नार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असो मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहम् भोगी सिद्धोऽहं बलवान् सुखी आढ्यो विजनवानस्मि क्वन्योऽस्ति सदृशो मया द्यक्षीदास्यामि मोदिष्य इत्यज्ञानविमोहितः अनेकचित्तविभ्रान्ता मोहजालसमावृतः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्महस्तं भाविता शब्दा धनमाना मदान्वितः यजन्ते नाम यज्ञस्ते दम्भेन विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संस्कृतः महात्मा परदेहेषु प्रतिस्वन्तोऽभ्यसूयकः तानहं दिशतः क्रूरान् संसारेषु नराधमान् क्षिप्यामजस्रशुभानाम् ईश्वरस्यैव योनिषो आसुरीं योनिमापन्ना मूढ़ा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोध तथा लोभ तस्मात् एतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेय ततो याति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रप्रमाणं ते कार्यः कार्यव्यवस्थितौ यद्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ओम तत्सइति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद विभाग योगो नाम षोडशोत्सवः। ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्र विधिमुत्सृज्य सयुजन्ते श्रद्धयान्वितः तेषां निष्ठा तु का कृष्ण सत्त्वबाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां स्वस्वभावजा सात्विकी राशि चैव तामसी चैतां शृणुः सतान्रूपा सर्वस्यः श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो
यो यश्रद्ध स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः राजसः प्रेताभूतगणांसान्ये यजन्ते तामसा जनः अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनः दम्भ अहंकार संयुक्ता कामरागबलान्वितः कर्षयन्त शरीरस्थं भूतग्राममचेतसः मा चैवान्त शरीरस्थं तावन् विद्यासुरश्निश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञः स्तप तथा दानं तेषां भेदमिमं शृणुः आयु सत्यबलारोग्यः सुखप्रीतिर्विवर्धनः रस्यः स्निग्धः स्थिराहृद्य आहारः सात्विकप्रियः कटकम्बललवणः लवणः तीक्ष्णरुक्षविदाहिनः आहारा सस्विष्ट दुःखशोकामयप्रदा यातयामं गतरसं भूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षभिर्यज्ञो विधिदृष्टो स युज्यते यश्चमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यद् यज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनम् अशिष्टान्नं मंत्रहीनं मदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवादिज गुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्य अहिंसां च शरीरं तप उच्यते अनुवेगकरं वाक्यं सत्यं प्रियहितं च यद् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते मनः प्रसाद सौम्यत्वं मौनमात्मविनिग्रह भाव संशुद्धिरित्येति तपोमानस उच्यते श्रद्धया परया तप्तं तपस्तत्रिविधं नरः अफलाकाङ्क्षिभिर्युक्तैर्सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यद् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्यो साधनार्थं वा तत्तामस उदाहृतं दातव्यमपि यद्दानं दीयतेऽनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं यत्युप्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिकृष्टं तद्दानं रासं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृत अवज्ञातं तत्तामस उदाहृतम् ओम तत्सैति निर्देशो ब्राह्मणस्त्रिविधस्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञस्य विहिता पुरः तस्माद् ओमित्य उदाहृत्य यज्ञदान तपक्रियः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तद्दित्य न अभिसन्धाय फलं यज्ञ तपक्रियः दानक्रियाश्च विविधः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येत्य प्रयुज्यते प्रशस्ते कर्मणि तदा तथा संच्छद्धः प्रार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदीनेत्या विधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यद् असदित्यः च्युते पार्थ न च तत्प्रेयनो इह ओम तत्सइति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्राद्धः त्रय विभाग योगो नाम सप्तदशोऽध्यायः। ओम श्री परमात्मने नमः। अथाष्टादशोऽध्यायः। अर्जुन उवाच संन्यासस्य महाबाहु तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेशं पृथक् केशि निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञः दानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमः त्यागो हि पुरुषव्यग्र त्रिविधः सम्प्रकृतितः यज्ञः दानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि च मनीषिणाम् एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मत्तमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहातस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायद्क्लेश भयात् त्यजेत् स कृत्वा रासं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुनः संगं त्यक्ता फलं चैव स त्यागः सात्विको मतः न दिष्ट कुशलं कर्म कुशलेनानुसज्जते त्यागी स्वत्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृतां शक्यं
त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यः विधीयते अनिष्टं मिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यः त्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथग्विष्टा दैवं चैवात्र पंचमं शरीरवाङ्मनोभिर्यत्कर्म प्रारभते नरः नायं वा विपरीतं वा पञ्चैति तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मति अस्य नाहंकृतो भावो दुर्धीयस्य न लिप्यते बुद्धिर्यस्य न लिप्यते हत्वापि स इमां लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञान त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्मसंग्रह ज्ञान कर्म च कर्ता च त्रिधैव गुणभेदता पृच्छते गुणसाङ्ख्याने यथा वशृणुतान्यपि सर्वभूतेषु एनैकं भावमव्ययमीक्षते अभिभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्तेन तु यद्ज्ञानं नानाभाव पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यतो कृष्णमपि अस्मिन् कार्ये सक्तं महैतुकम् अथस्त्वार्थ बदलकल्पं च तत्तामसमुदाहृतं नियतं संगरहित मरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यतः सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजस समुदाहृतम् अनुबन्धं क्षयं हिंसां मनवीक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसंगोहनं वादी धृत्युत्साहत समन्वित सिद्ध्यो निर्विकार कर्ता सात्विक उच्यते रागी कर्मफल प्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षः शोकान्वितः कर्ता राजसः परिकीर्तितः अत्युक्तः प्राकृतस्तब्ध षठो निष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं कृद्धितैश्चैव गुणस्तत्रिविधं शृणो प्रोच्यमानमशेषेण पृथक्तेन धनञ्जयः प्रवृत्तिं च निवृत्तिं च कार्यकार्ये भयाभये बन्धमोक्षं च या भीति बुद्धि सा पार्थ सात्विकी या धर्मम अधर्मं च कार्यं च कार्यमेव च यथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्मीति या मन्यते तमसावृता सर्वान्थ विपरीतां सह बुद्धि सा पार्थ तामसी धृत्या या धारयते मनः प्राणेन्द्रियक्रियाः योगेनाभ्यभिचारिण्यः धृति सा पार्थ सात्विकी या तु धर्म कामार्थं धृत्या धारयतेऽर्जुनः प्रसंगेन फलकांक्षी धृति सा पार्थ राजसी या स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधः धृति सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभः अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यदग्रे विषमीव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजं विषय इंद्रिय संयोगाद तदग्रेय मृतोपमं परिणामे विषमिवः तत्सुखं रासंस्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निन्द्रालस्य प्रमादित्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवीषु वा पुनः स्वत्वं प्रकृतिजैर्मुक्तं यदिभिः शास्तिभिर्गुणैः ब्राह्मणः क्षत्रियभिषां शूद्राणां च परन्तपः कर्माणि प्रविभक्तानि स्वभावप्रभविर्गुणैः समोदम तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युधि चापल्यं लालयं दानमीश्वरभावश्च छात्रं कर्म स्वभावजं कृषि गौरक्ष वाणिज्यं वैश्यः कर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वस्वे कर्मण्यविरतः संसिद्धिं लभते नरः स्वकर्मः निरतः सिद्धिं यथा विन्द्यति तशृणुः यतः प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च सिद्धिं विन्द्यन्ति मानवः श्रेयान् सधर्मो विगुणः परधर्मास्वनुतिष्ठताद् स्वभावनियतं कर्म कुर्वमाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण
धूमेनाग्निरिवावृता असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृह नैष्कर्म्य सिद्धि परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निश्चयाज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो विदस्य च विविक्तसेवी लघुभाषी यथा वाक्याय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समस्तर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावन्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशति तदनन्तरं सर्वकर्माण्यपि सदा कुर्माणो मद्व्यपाश्रयः मत्प्रसाद अवाप्नोति शाश्वतं पदमव्ययं चेतसः सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चित्त्वत्महङ्कारं न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं निक्षसि यन्मोहाद् करिष्यस्य वशोऽपि बत ईश्वरः सर्वभूतानां हृदयेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृशैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मनः भव मद्भक्तो मद्याजी मां नमस्कुरु मामवैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषुवे वाच्यं न च माम्भ्योऽभ्यसूयति यैमं परमं गुह्यं मद्भक्ति स्वविधास्यति भक्तिं मयि परां कृत्वा मामे विश्यत संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मान् धन्यप्रियतरो भुवि अधिशीते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाह मिष्टः स्यामिति मे मतिः श्रद्धानवान् सूयश्च शृणुयादपि यो नरः सोऽपि हि मुक्तशुभान् लोका प्राप्नुयात् पुण्यकर्मणां क्वचिद् एतश्रुतं पार्थ त्वयैकाग्रेण चेतसा क्वचिदज्ञानसम्मोह प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्ध्वा तत्प्रसादात् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम्युपदश्रौतम् अद्भुतं रोमहर्षणं व्यासप्रसादाद् श्रुत्वा एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्ण साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिमदद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरि विस्मयो मे महाराज हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मतिर्ममः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मतिर्ममः ओं तत्सइति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं श्रीकृष्णं वन्दे जगद्गुरुम्।